चर्पटपञ्जरिकास्तोत्रम् दिनमपि रजनी सायं प्रातः शिशिरवसन्तौ पुनरायातः कालः क्रीडति गच्छत्यायुस्तदपि न मुञ्चत्याशावायुः भज गोविन्दं गोविन्दं भज मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुक्रुं करणे अग्रे वह्निः पृष्ठे भानु रात्रौ चिबुकसमर्पितजानुः करतलभिक्षा तरुतलवासस्तदपि न मुञ्चत्याशापाशः भज गोविन्दं भज मूढमते यावद् वित्तोपार्जनसक्तस्तावन्निज परिवारो रक्तः पश्चाद्धावति जर देहे वार्तां पृच्छति कोऽपि न गेहे भज गोविन्दं भज मूढमते जटिलो मुण्डीलुञ्चितकेशः काषायाम्बर बहुकृतवेषः पश्यन्नपि च न पश्यति लोको युदरनिमित्तं बहुकृतशोकः भज गोविन्दं भज मूढमते भगवद्गीता किञ्चिदधीता गङ्गाजललवकणिका पीता सकृदपि यस्य मुरारिसमरे च तस्य यमः किं कुरुते चर्चां भज गोविन्दं भज मूढमते अङ्गङ्गलितं पलितं मुण्डं दशनविहीनं जातं तुण्डं वृद्धो याति गृहीत्वा दण्डं तदपि न मुञ्चत्याशापिण्डं भज गोविन्दं भज मूढमते बालस्तावत् क्रीडासक्तस्तरुणस्तावत् तरुणीरक्तः वृद्धस्तावत् चिन्तामग्नः पारे ब्रह्मणि कोऽपि न लग्नः भज गोविन्दं भज मूढमते पुनरपि जननं पुनरपि मरणं पुनरपि जननी जठरे शयनम् इह संसारे खलु दुस्तारे कृपया पारे पाहि मुरारे भज गोविन्दं भज मूढमते पुनरपि रजनी पुनरपि दिवस पुनरपि पक्षः पुनरपि मासः पुनरप्ययनं पुनरपि वर्षं तदपि न मुञ्चत्याशामर्षं भज गोविन्दं भज मूढमते वयसि गते कः कामविकारः शुष्के नीरे कः कासारः नष्टे द्रव्ये कः परिवारो ज्ञाते तत्त्वे कः संसारः भज गोविन्दं भज मूढमते नारीस्तनभरनाभिनिवेशं मिथ्यामायामोहावेशम् एतन्मांसवसादिविकारं मनसि विचारय पारं भज गोविन्दं भज मूढमते कस्त्वं कोऽहं कुत आयात कामे जननी को मे तातः इति परिभावय सर्वमसारं विश्वं त्यक्त्वा स्वप्नविचारं भज गोविन्दं
श्रीपतिरूपमजस्रं नेयं सज्जनसङ्गे चित्तं देयं दीनजनाय च वित्तं भज गोविन्दं गोविन्दं भज मूढमते यावज्जीवो निवसति देहे कुशलं तावत् पृच्छति गेहे गतवति वायौ देहापाये भार्या बिभ्यति तस्मिन् काये भज गोविन्दं भज मूढमते सुखतः क्रियते रामाभोगः पश्चाद्धन्तशरीरे रोगः यद्यपि लोके मरणं शरणं तदपि न मुञ्चति पापाचरणं भज गोविन्दं भज मूढमते प्रत्याचरपटविरचितकन्थः पुण्यविवर्जितपन्थः नाहन्नत्वन्नायन् लोकस्तदपि किमर्थं क्रियते शोकः भज गोविन्दं भज मूढमते कुरुते गङ्गासागरगमनं व्रतपरिपालनमथवा दानं ज्ञानविहीनः सर्वमतेन मुक्तिं न भजति जन्मशतेन भज गोविन्दं भज मूढमते प्राप्ते सन्निहिते मरणे नहि रक्षति डुकुरुं करणे नहि रक्षति डुकुरुं करणे नहि रक्षति डुकुरुं करणे इति श्रीमच्छङ्कराचार्य विरचितं चर्पटपञ्जरिका स्तोत्रं सम्पूर्णम्।